श्रीगणेशाय नमः। अथ श्रीचन्द्रस्तोत्रम्। नमश्चन्द्राय सोमायिन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानाम् आप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः। ओषधीनां च यो राजा स सोमः प्रीयतां मम। श्रीचन्द्रदेवार्पणमस्तु। नमश्चन्द्राय सोमायिन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानाम् आप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः। ओषधीनां च यो राजा स सोमः प्रीयतां मम। श्रीचन्द्रदेवार्पणमस्तु। नमश्चन्द्राय सोमायिन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानाम् आप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः। न भयं विद्यते तस्य
कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः। ओषधीनां च यो राजा स सोमः प्रीयतां मम। श्रीचन्द्रदेवार्पणमस्तु। नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे। विलोहिताय शुभ्राय शुक्लाम्बरधराय च। त्वमेव सर्वलोकानाम् आप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च। ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः। ओषधीनां च यो राजा स सोमः प्रीयतां मम। श्रीचन्द्रदेवार्पणमस्तु। नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे। विलोहिताय शुभ्राय शुक्लाम्बरधराय च। त्वमेव सर्वलोकानाम् आप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च। ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः। ओषधीनां च यो राजा स सोमः प्रीयतां मम। श्रीचन्द्रदेवार्पणमस्तु। नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे। विलोहिताय शुभ्राय शुक्लाम्बरधराय च। त्वमेव सर्वलोकानाम् आप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च। ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। ओषधीपतये तुभ्यं रोहिणीपतये नमः।
इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्रकृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः ओषधीनां च यो राजा स सोमः प्रीयतां मम श्रीचन्द्रदेवार्पणमस्तु नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानाम् आप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः ओषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्रकृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः ओषधीनां च यो राजा स सोमः प्रीयतां मम श्रीचन्द्रदेवार्पणमस्तु नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानाम् आप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः ओषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्रकृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः ओषधीनां च यो राजा स सोमः प्रीयतां मम श्रीचन्द्रदेवार्पणमस्तु नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानाम् आप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां
ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः ओषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः ओषधीनां च यो राजा स सोमः प्रीयतां मम। श्रीचन्द्रदेवार्पणमस्तु। नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानाम् आप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः ओषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः ओषधीनां च यो राजा स सोमः प्रीयतां मम। श्रीचन्द्रदेवार्पणमस्तु। नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानाम् आप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः ओषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः ओषधीनां च यो राजा स सोमः प्रीयतां मम। श्रीचन्द्रदेवार्पणमस्तु। नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानाम् आप्यायनकरः सदा।
क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः ओषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्रकृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः ओषधीनां च यो राजा स सोमः प्रीयतां मम श्रीचन्द्रदेवार्पणमस्तु नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानाम् आप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः ओषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्रकृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः ओषधीनां च यो राजा स सोमः प्रीयतां मम श्रीचन्द्रदेवार्पणमस्तु नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानाम् आप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः ओषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्रकृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः ओषधीनां च यो राजा स सोमः प्रीयतां मम श्रीचन्द्रदेवार्पणमस्तु नमश्चन्द्राय सोमायेन्दवे
दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानाम् आप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः ओषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्रकृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः ओषधीनां च यो राजा स सोमः प्रीयतां मम श्रीचन्द्रदेवार्पणमस्तु नमश्चन्द्राय सोमायेन दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानाम् आप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः ओषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्रकृतं पापं
तारापतिर्विशेषतः ओषधीनां च यो राजा स सोमः प्रीयतां मम श्रीचन्द्रदेवार्पणमस्तु। नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानाम् आप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः ओषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्रकृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः ओषधीनां च यो राजा स सोमः प्रीयतां मम श्रीचन्द्रदेवार्पणमस्तु। नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानाम् आप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः ओषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्रकृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः ओषधीनां च यो राजा स सोमः प्रीयतां मम श्रीचन्द्रदेवार्पणमस्तु। नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानाम् आप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः ओषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः
न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्रकृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः ओषधीनां च यो राजा स सोमः प्रीयतां मम श्रीचन्द्रदेवार्पणमस्तु नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानाम् आप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः ओषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्रकृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः ओषधीनां च यो राजा स सोमः प्रीयतां मम श्रीचन्द्रदेवार्पणमस्तु।